श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा कृते। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्ग्रये। श्रीमद्भागवताख्योऽयं प्रत्यक्षकृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। श्री यज्ञवराहमूर्तिस्तुतिः। ऋषयो ऊचुः हितं जितं तेजितयज्ञपावन त्रयीं तनुं स्वां परिधुन्वते नमः। यत्रोमगर्तेषु निनिल्युरध्वराः तस्मै नमः कारणसुखराय ते। रूपं तवैतन्ननु दुष्कृतात्मनां दुर्दर्शनं देव यदध्वरात्मकम्। छन्दांसि यस्य त्वचि बर्हिरोम स्वाज्यं दृशीद्वङ्घ्रिषु चातुर्होत्रम्। सृक्तुण्ड आसीद्ध्रुव ईशनाशयोः इडोधरे चमसा कर्णरन्ध्रे। प्राशित्रमास्ये ग्रसने ग्रहास्तु ते यच्चर्वणं ते भगवन् अग्निहोत्रम्। दीक्षानुजन्मोपसदशिरोधरम् त्वं प्रायणीयोदयनीयदंष्ट्रः। जिह्वा प्रवग्यस्तव शीर्षकं क्रतोः सव्यावसद्यं शिदयोऽसवोहिते। सोमस्तु रेतः सवनान्यवस्थितिः संस्था विभेदास्तव देवदातवः। सत्राणि सर्वाणि शरीरसन्धिः त्वं सर्वयज्ञक्रतुर् इष्टिबन्धनः। नमो नमस्ते अखिलमन्त्रदेवता द्रव्याय सर्वक्रतवे क्रियात्मने। वैराग्यवत्यात्मजयानुभावित ज्ञानाय विद्या गुरवे नमो नमः। दंष्ट्राग्रकोट्या भगवंस्त्वयान्दृता विराजते भूतरभूसभूधरा। यथा वनानि सरतो तथा वृता मदङ्गजेन्द्रस्य सपत्रपद्मिनी। त्रयीमयं रूपमिदं च सौकरम् भूमण्डलेनातद्धताद्वितेन ते। चकास्त्रिशृङ्घोटगणेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः। संस्थापयैनां जगतां सतुष्टुषां लोकाय पत्नीम् असि मातरं पिता। विधेम चास्यै नमसा सह त्वया यस्यां स्वतेजोऽग्निमिवारणावदाः। कश्रद्दधीतान्यतमस्तव प्रभो रसां गताया भुव उद्विबर्हणम्। न विस्मयोऽसौ त्वयि विश्वविस्मये यो माययेदं ससृजेति विस्मयम्। विधुन्वता वेदमयं निजं वपुः जनस्तपः सत्यनिवासिनो वयम्। तटाशिकोद्धूत शिवाम्बुबिन्दुभिः विमृज्यमाना वृषमीशपाविताः। स वै बत पृष्ठमतिस्तवैष ते यः कर्मणां पारम् अपारकर्मणः। यद्योगमाया गुणयोगमोहितम् विश्वं समस्तं भगवन् विदेहिशम्। स वै पथभ्रष्टमतिस्तवैष ते यः कर्मणां पारम् अपारकर्मणः। यद्योगमाया गुणयोगमोहितम् विश्वं समस्तं भगवन् विदेहिशम्। इति श्री यज्ञवराहमूर्तिस्तुतिः समाप्ता। सर्वत्र गोविन्द नाम संकीर्तनम्। गोविन्द गोविन्द। श्री हरिये नमः।